त्वच्छिद्रेण पवित्रेण सूर्यस्य रश्मिः आद्येन श्रवयामि ॐ मधुवतारतायते मधुक्षरं विपिन्नवः मा पेर्ना सन्तोषदेवदमक्षादोषेवदोत्पार्थिवं रजः मधुर्जौरस्तु न पिता मधुवान्नो वनस्पतिर्मधुभागुमस्तु सूर्यः मा पेर्गावो भवन्तु नः भद्रा श्रवयामि स्वादुपवस्त्रदिव्याय जन्मने स्वादेन्द्राय स्वामीनाम्ने स्वादर्मित्राय वरुणाय वायवे बृहस्पतये मधुमानं मदोक्षां श्री वरसिद्धिविनायक स्वामी देवताभ्यो नमो नमः पंचामृतस्नानं समर्पयामि फलोदकस्नानं या पदिनीत्या फलापुष्पाय चर्पिणीं बृहस्पते प्रसवस्तानो मुञ्चन्तगुं हसः फलोदकस्नानान्तरं शुद्धोदकस्नानं समर्पयामि ॐ सत्योजातं प्रपद्यामि सत्योजाताय वै नमो नमः भवे भवेनादिभवे भवस्वः भवोद्भवाय नमः नमो वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविकरणाय नमः बलविकरणाय नमः बलाय नमः बलप्रमथनाय नमः सर्वभूतिदमनाय नमः मनोन्मनाय नमः अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते सर्वद्रुभ्यः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपते ब्रह्मणोऽधिपते ब्रह्मा शुभो मे अस्तु सदा शुभो शान्ति वृक्षोदनिल्वः तस्य फलानि कपतां सन्तु माजान्तरालयाभिषभाख्या अलक्ष्मीः उपैतु मां देवस्सखीर्तिश्चमणिना सह प्रादुर्भूतोऽस्मिराश्रयेष्कीर्तिवृद्धिं स्वत्विवादानां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान्निर्नोदने दुरादर्शां नित्यपुष्टां गरीचिनीं अलक्ष्मीर्मेनश्यतु मनसः काममाभूतिं वरस्वत्यावशीमयीं पशूनागं रूपमन्नस्यामयि श्रीश्रियतां यशः कर्तमेन प्रजा भूता मयि सम्भवकर्तमा श्रियं वाचय मे कुले मातरं पद्ममालिनीम् आपस्रजं रसिद्धानि सिद्धीनवसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः आर्द्रां यःकर्णीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः आवः जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं प्रभूतं गावोदास्योऽस्वा विन्देयं पुरुषाणां यश्रुते प्रयतो भूत्वा विजातास्यमन्वं श्रियः श्रीकामसर्वं जपेत् आनन्दकन्दमश्रीकाचित्रीत इति विश्रुता हृदयस्ते हृदयपुत्र
पद्मपत्राश्रयं श्रीदेवी देवता पद्मासने पद्मभूतो पद्माक्षि पद्मसंभवे त्वं मां भजस्व पद्माक्षि येन सौख्यं लभाम्यहं घोरतं प्रजानां भवसि माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीर्महालक्ष्मी वोस्महे धनमज्ञधनं वायुः धनं सूर्यो धनं वसुः धनमिन्द्रोर्बृहस्पतिर्वर्णं धनमश्नुते वैनदेयसोमं विभसोमं विभुवृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनी न क्रोरो न तथात्सर्यं न लोभो नाकान्ति भवन्ते कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षन्तु ते विभावरी दिवो अम्रस्य विद्युतः रोहन्तु सर्वबीजान्यपुत्रह्मत्पुषोजयीं पद्मः प्रिये पद्मिनि पद्महस्ते पद्मालये पद्मतलायताक्षी विश्वप्रिये विष्णुमनोनुकूले सत्पादपद्मं मयि सन्निधस्व यासा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनवर्णमितां शुभ्रवस्त्रोत्तरीया लक्ष्मीर्विद्यैर्गजेन्द्रैर्मणिगणकस्तैः स्नापितां श्रीरङ्गदाभीश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यबिम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मीः सरस्वतीं श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्न मम सर्वदा वराङ्कुशौ पाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरी नारायणि नमोऽस्तुते ॐ सत्त्वमितामापदन्तु यत्र धीरा मन्त्रैषां लक्ष्मीर्निहितादिवाजीं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवतीं धीनामवित्रैवतु ॐ गौरीमिमाय सलिलादिदक्षस्ते कपदी द्विपदी सा चतुष्पदीम् अष्टापदी नवपदी बभूषी